योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय पुरुषाय तुभ्यम् अपार करुणासिन्धुं ज्ञानदं शान्तरूपिणं श्रीचन्द्रशेखरगुरुं प्रणमामि मुदान्वहम्। वस्तुतः ईदृशः अवसरः अस्माकं संस्कृतज्ञानां भवतु इति विचिन्त्य ऐदं प्राथम्येन अस्माभिः भविष्यद्भारतजनैः कश्चन प्रयत्नः विहितः। अत्र आरम्भः एवं भवति, संस्कृते आयुर्वेदस्य विषये च किञ्चित् अस्माकं श्रोतृगणानाम् अथवा ये तत्र ट्विट्टर् वासिनः भवन्ति तेभ्यः किञ्चित् बोधः भवतु इतिवत् अस्माकं सङ्कल्पः आसीत्। तदर्थम् अद्य अयं कार्यक्रमः आरभते। तत्र आदौ अस्माकं भाषणार्थं अत्र भवन्ति उपस्थिताः भवन्ति प्रोफेसर् एस् वेणुगोपालन् वर्याः, ये तावत् वेदविदुषः सन्ति, पुनश्च आयुर्वेदमहाविद्यालये बहुभ्यः कालेभ्यः संस्कृतं बोधयन्तः बहून् आयुर्वैद्यान् अद्य ये भवन्ति भारते प्रायशः उपसहस्रं वैद्यकाः एतेषां छात्राः भवन्ति इति वक्तुं वयं शक्नुमः। एवं इदानीम् आयुर्वेदं पुनः संस्कृतमिति अस्माभिः भिन्नरूपेण न दृश्यते, परं स्थितिः तथा भवति। आयुर्वेदवैद्याः ये भवन्ति तेषां मूलभाषा अन्या, केवलं तत्र पठनार्थं संस्कृतं, मूलभाषा अन्या इति जाता। एवं ये संस्कृतज्ञाः भवन्ति ते तावत् आयुर्वेदः इति भिन्नः विषयः अस्ति। अतः अस्माकं नास्ति, केवलं तत्र दर्शनादिकम् अन्यत् शास्त्रादिकं भवति, आयुर्वेदः इति भिन्नः विषयः इति केचन मन्यन्ते। तेषां कृते इदं बोधनार्थमेव अस्माभिः ईदृशः अवकाशः प्रकल्प्य एवं किञ्चित् जनानां मनसि आयुर्वेदः संस्कृतम् इति भिन्नं नास्ति इति वक्तुं, पुनः ये वैद्याः सन्ति आयुर्वेदवैद्याः तेपि किञ्चित् संस्कृतस्य पठने वा तत्र अवगमने वा अनुगमने वा संस्कृतस्य अनुरोधः भवतु इति धिया च ईदृशः कार्यक्रमः अस्माभिः क्रियते। अस्माभिः नाम ये तावत् आयुर्वेदे संस्कृते च इच्छुकाः भवन्ति ते कुर्वन्तः भवामः। तत्र प्राधान्यतया तत्र अस्माकम् आचार्याणां मार्गदर्शनेन बहवः कार्यक्रमाः तत्र चलन्ति। अन्यः अत्र अस्माकं अत्र भाषणार्थम् आगतः अस्ति वैरमुत्तुमहोदयः। एषः तावत् संस्कृतभारतीद्वारा संस्कृतं सम्यक् ज्ञात्वा पुनः आयुर्वेदस्य BAMS इति यद्भवति तत्र सः इदानीं समाप्तप्रायः अस्ति। तत्र छात्रः इदानीं वैद्यश्च, यथा शिक्षाशास्त्री मध्ये छात्राध्यापकः इति भवति प्रयोगः, तथा अत्र वयं वक्तुं शक्नुमः छात्रवैद्यः अस्ति इति। तादृशं एतेषां कथं तत्र आयुर्वेदस्य क्षेत्रे संस्कृतस्य प्रयोगः कथं भवति इतिवत्, पुनः शास्त्राध्ययने नाम ईदृश आयुर्वेदमपि शास्त्रमिति अस्माभिः कर्तव्यं, तर्हि अस्य कथं नयनं नाम लोकेभ्यः प्रदानम् इत्यादिकम् अस्माभिः अस्मिन् स्पेस् मध्ये चर्च्यते इतः परम् आगम्यमानेषु अवसरेषु। अद्य तावत् आदौ अस्माकम् आचार्याः भवन्ति वेणुगोपालन् वर्याः। ते तावत् संस्कृतेन आयुर्वेदस्य आवश्यकता का भवति, आयुर्वेदम् इति केवलं तत्र यथा MBBS जनाः भवन्ति तादृशम् अस्माभिः कर्तुं शक्यते, पुनः अस्य संस्कृतेनैव आयुर्वेदस्य तादृशं यथा भवति तत्र ग्रन्थाः तथैव पठनेन कः लाभः, किमर्थं करणीयम् इत्यादिकान् विषयान् यद्यपि बहुत्र वदन्ति, इदानीम् अद्य अत्र करिष्यन्ति।
एवं वैरमुत्तमहोदयः तावत् सरलसंस्कृतेन शास्त्राध्ययनम् इति विषये, नाम शास्त्रं नाम प्रौढरूपेण भविष्यति इति न चिन्तनीयं, सरलसंस्कृतेनापि अस्माकं नाम भाषणे यदि आनीयते भाषा तर्हि सरलरूपेण भवति इत्यादिकमार्गदर्शनपुरस्सरम् अद्य अस्माकम् अतिथि भाषेते। तद् वयम् आदौ अहं प्रार्थये अस्माकम् आचार्याः स्वभाषण प्रारम्भेण अस्मान् अनुगृह्णन्तु इति। आचार्याः इतः परं भवताम् अस्ते। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। भविष्यद्भारतस्य प्रायोजनेन अयं कार्यक्रमः अत्र ट्विटर् स्पेस् इति दले आयुर्वेदस्य विषये अस्माभिः इदानीं किञ्चित् चिन्त्यते। आयुर्वेदः अद्यतनचर्चाविषयः। आयुर्वेदस्य संस्कृतेन सह कः सम्बन्धः इति अस्माभिः अद्य प्रधानतया स्वीकृत्य चिन्त्यते। वयं जानीमः अस्माकं देशस्य नाम भारतदेशः। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तत् भारतं नाम भारती यत्र सन्ततिः इति विष्णुपुराणवचनम्। विष्णुपुराणे भगवान् वेदव्यासः एवं ब्रवीति, समुद्रस्य उत्तरभागे हिमवत् पर्वतपर्यन्तं विद्यमाना या भूमिः भूप्रदेशः, एवं हिमवतः दक्षिणे भागे आसमुद्रपर्यन्तं विद्यमानः यः भूभागः तस्य भारतम् इति नाम इति सः इमां भूमिं परिचाययति वेदव्यासः। अद्यत्वे वयं पश्यामः, इंडिया इज मेड ऑफ यूनियन स्टेट्स, यूनियन ऑफ स्टेट्स इज इंडिया इति जनाः वदन्तः सन्ति। ओन्ड्रियम् इति चिन्तयन्ति। किमपि किमपि नूतनैः शब्दैः कथञ्चिदपि वयं एकीकृताः न, वयं सर्वथा पृथग्भूताः एव, तथापि वयं केवलं निर्वहणसौकर्याय वयं एकीकृताः स्मः। यदा कदापि वयं पार्थक्यं सम्पादयितुं शक्नुमः इति भ्रमम् उत्पादयन्ति जनानां मनसि। विशिष्य तमिळ्नाडु मध्ये राजकीयदलेषु विद्यमानाः इदानीं शासने ये उपविष्टाः भवन्ति तेषां तथा चिन्ता अस्ति। वस्तुतः तथा नास्ति। सहस्रं वर्षेभ्यः अयं भूभागः, यः भूखण्डः भवति विश्वस्मिन्, उत्तरं यत् समुद्रस्य उत्तरस्मिन् भागे यः अस्ति भूभागः, हिमाद्रेश्चैव दक्षिणं, हिमवतः पर्वतात् दक्षिणे भागे आसमुद्र कन्याकुमारी पर्यन्तं विद्यमानो यः भूभागः भवति तस्य भारतम् इति नाम ददाति वेदव्यासः। अति पञ्च यावत् सहस्र नाम असंख्याकाः वर्षाः गताः भवन्ति। एकैकः एकैकं कालं वदति। पुराणस्य कालः एवं, वेदस्य कालः एवम् इति ब्रिटिश् जनानां तत्र रिसर्च् द्वारा ते यत् ज्ञातवन्तः तदाधारेण वेदस्य कालम् एवं पुराणस्य कालम् इति कालनिर्णयं कुर्वन्ति। वस्तुतः भारतीयानां दृष्टौ कस्यापि कालः नास्ति। यतः कालः निरवधिकः, तस्य अवधिरेव नास्ति। आरम्भः कदा आरब्धः इत्यपि वयं न जानीमः, कदा समाप्नोति इत्यपि वयं न जानीमः। कालो हि निरवधिकः विपुला च पृथ्वी इति कवयः वदन्ति। अतः अन्यदपि धाता यथा पूर्वमकल्पयत् इति वेदः वदति। पूर्वं यदेव जातमासीत् तदेव पुनः पुनः जायते। अतः नूतनतया किमपि इदानीं न भवति। वयं जानीमः 28तमे कलियुगे इति वदामः। इदानीं कृतयुग, त्रेतायुग, द्वापरयुग, कलियुग इति 4 युगाः भवन्ति इति वयं जानीमः। एकैकस्यापि युगस्य
इयान् कालः इति कालनिर्देशः कृतः अस्ति। एवं चतुर्युग नाम यत् एक परिधिः यदा समाप्नोति तदा पुनः एव कृतयुगात् आरभ्यते कालः। अतः एकैकस्मिन्नपि पर्याये कलियुगः भवति। एकैकस्मिन्नपि कलियुगे यथावत् पूर्वं पूर्वस्मिन् कलियुगे ये घटनाः याः घटनाः जाताः ताः एव घटनाः पुनः जायन्ते। अतः पुनः पुनः घटनानां जायमानत्वात् कुत्रापि वयं कालेषु अधिकं तात्पर्यं न कुर्मः। अतः शङ्कराचार्यस्य कालः कः इति चेत् अस्माकं मध्ये एविडेन्स् किमपि नास्ति। अस्ति चेत् एकैकः वदति मम 8th सेञ्चुरी एडि इति वदति। वयं वदामः BC इति आदिशङ्कराचार्यस्य कालं वदामः। ज्योतिषशास्त्रज्ञाः तदातन इदानीमपि पश्यतु ट्विट्टर् मध्ये वयं पश्यामः महाभारतस्य कालनिर्णयविषये नीलेश नीलकण्ठ ओक् महोदयः एकम् अभिप्रायं वदति। जयश्री सारनाथन् महाभागः अन्यम् अभिप्रायं वदति। यमं पंडित सरस्वती फिल्म्स महोदयः अन्यम् अभिप्रायं वदति। एकैकया दृष्ट्या महाभारतस्य कालनिर्णये प्रयत्नं कुर्वाणाः सन्ति। तथापि इदमित्थम् इति अस्माकं पुरतः कापि दृष्टिः एतावता नोत्पन्ना भवति। नाम एकैक एविडेन्स् स्वीकृत्य एवमेव इति वदति। अन्यः अन्यद् वदति। तद्विषये अस्माकम् अपेक्षितमात्रया अनुभवः अपि नास्ति, नाम एतदपि नास्ति, प्रवेशः अपि नास्ति। अतः वयं ये यद्वदन्ति तदेव वयम् अङ्गीकुर्मः। एवमस्ति स्थितिः कालस्य विषये। अतः कालविषये अस्माकं तु बहु चर्चा नास्ति, बहु विचारः अपि नास्ति। अतः धाता यथा पूर्वम् अकल्पयत् इति वेदवाक्यम् अनुसृत्य पूर्वं ब्रह्मा यादृशमेव जगत् सृष्टवान् तादृशमेव जगत् इदानीमपि सृष्टवान् अस्ति। अतः अत्र किमपि नूतनं नास्ति। पूर्वस्मिन् त्रेतायुगे रामावतारः आसीत्, द्वापरयुगे कृष्णावतारः आसीत्। एवं तत्तद्युगे याः घटनाः यस्मिन् क्षेत्रे जाताः भवन्ति तेषु एव क्षेत्रेषु पुनः अपि जायन्ते अथवा अन्येषु अपि क्षेत्रेषु जायन्ते। इदानीं वयं तमिळ्नाडुराज्ये कुत्रापि वयं मन्दिरं गच्छामः चेत् तत्र रामायणेन वा महाभारतेन वा सम्बन्धतया यां काञ्चित् कथां ते वदन्ति। रामः अत्रैव तलतर्पणं कृतवान्, रामः अत्रैव एतत् कृतवान्, तत् पापपरिहारार्थं देवेन्द्रः अत्र तपस् कृतवान् इत्यादि पुराणेषु याः घटनाः दृश्यन्ते ताः सर्वाः अपि घटनाः एकैकस्मै अथवा एकैकस्मिन्नपि ग्रामे विद्यमानेन येन केनचित् देवालयेन सह वयं सम्बन्धं कृत्वा वदामः। सा एव घटनाः पुनः अन्यत्रापि उत्तरभारते जाताः भवन्ति इति अन्ये वदन्ति। तर्हि एकस्य रामायणस्य कथायां सम्बद्धानि स्थानानि कथं भिन्नभिन्नस्थानेषु भवन्ति इति विचारः यदा कृतः तदा दैवत्यन्कुरल् मध्ये महास्वामिनः काञ्ची शङ्कराचार्यस्वामिनः एतदेव वदन्ति। एकवारमेव रामायणं जातम् इति कः वदति? रामः प्रति त्रेतायुगम् अवतारं करोति, कृष्णः प्रति द्वापरयुगम् अवतारं करोति, शङ्कराचार्यः प्रति कलियुगम् अवतारं करोति। तर्हि शङ्कराचार्यस्य इदानीं कृतः अवतारः 28तमः अवतारः। साक्षात् भगवान् शङ्करः एव शङ्कराचार्यरूपेण आगच्छति, भूमौ अवतरति। शम्भोर्मूर्तिः चरति भुवने शङ्कराचार्यरूपः। अतः वयं तत्र किमपि कालविषये अधिकं परिगणनां न कुर्मः। परं देशविषये अस्माकं परिगणना अस्ति। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद् भारतं नाम। वर्षम् इत्यस्य अत्र देशः इति नाम। भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे इति वदामः खलु। भारतवर्षे नाम भारतदेशे। देशः नाम भूभागविशेषः। कः भूभागः? हिमवतः दक्षिणे भागे एवं समुद्रात् उत्तरभागे विद्यमानः यः भूभागः स एव भारतम्। तत्र ये जनाः भवन्ति, जायन्ते, जन्म प्राप्नुवन्ति तेषां भारती इति निर्देशः, व्यपदेशः। अतः वयं सर्वे भारताः भवामः। तस्मात् युध्यस्व भारत इति कृष्णः गीतायाम् अर्जुनं प्रति वदति चेत् भा नाम ज्ञानम् इत्यर्थः, रत इत्यस्य उत्साही इत्यर्थः। येषां ज्ञानस्य अर्जने तात्पर्यमस्ति, येषां ज्ञानस्य अर्जने तात्पर्यमस्ति, उत्साहः अस्ति, ध्यानमस्ति, उत्सुकता अस्ति, ते भारताः।
तत् सन्ततयः भारतीयाः भवन्ति। तर्हि अस्माकं देशे भारतः इति के भवन्ति इति चेत् अनेके ऋषयः मुनयः सम्पूर्णं स्वस्य दैहिकं सुखं त्यक्त्वा वनं गत्वा तत्र उपविश्य परब्रह्मतत्त्वं मन्वानः एव ते मुनयः जाताः भवन्ति। मन्यते इति मुनिः, पृच्छति तत्त्वस्य पारं गच्छति इति सः ऋषिः। अतः एते ऋषयः मुनयः यत् तत्त्वम् इदं सर्वमपि जगत् सृजति तत् तत्त्वम् उद्दिश्य ते तपः कृत्वा ततः साक्षात्कारं प्राप्य विविधानि शास्त्राणि ते दत्तवन्तः। षड् दर्शनानि, आत्मदर्शनम् एकैकः अपि महर्षिः स्वस्य दर्शने यत् सः दृष्टवान् तदेव दर्शनरूपेण अस्माकं पुरतः दत्तवान् अस्ति। तत्सर्वं कुतः इति चेत् वेदतः एव। स भूरिति व्याहरत् स भूमिमसृजत इति भूः इति शब्दः प्रथमम् उत्पन्नः, ततः भूमेः उत्पत्तिः जाता इति उपनिषद् वदति। अतः वेदशब्दादेव भूमेः, अत एव खलु अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं निवर्तते अर्थभावेन प्रक्रिया जगतो यतः इति वाक्यपदीये हरिकारिकायां ब्रह्मकाण्डे प्रथमः श्लोकः। महाभाष्येऽपि इदमेव तात्पर्यं ध्वनिसिद्धान्तस्य निरूपणावसरे क्रियते स्मशान्निके। अतश्च वयं पश्यामः चेत् शब्दादेव अयं शब्दादेव प्रवितः इति ब्रह्मसूत्रमपि अस्ति। वेदशब्दादेव परब्रह्म विषये वयं जानीमः। ब्रह्मविदा आप्नोति परं तदेशाप्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म इति उपनिषदः वदन्ति परब्रह्म विषये। अतः शब्दादेव, वेदशब्दादेव वयं परब्रह्म इति किञ्चित् तत्त्वमस्ति, तदेव परब्रह्म इदं सम्पूर्णं जगत् सृजति, तदेव परिपालयति, तस्मिन्नेव पुनः इदं जगत् लयं प्राप्नोति इति उपनिषद् मन्त्रः सूचयन्ति। अतः शब्दतत्त्वतः एव वयं ब्रह्मतत्त्वं जानीमः इति शब्दब्रह्म तदुपरि एव नित्यब्रह्म इति भवति। अतः एवं वयं पश्यामः चेत् वयं सर्वेपि वेदस्य प्रामाण्यम् अङ्गीकृत्य आस्तिकदर्शनानि षट् समुत्पन्नानि भवन्ति। यत्र मीमांसा दर्शनम् अनन्तरं तदुपरि वेदान्तदर्शनं, पूर्वमीमांसा, उत्तरमीमांसा इति कर्माणि अधिकृत्य तत् दर्शनं, कथं कर्मद्वारा चित्तशुद्धिं प्राप्य चित्तशुद्धिद्वारा मोक्षः इति पूर्वमीमांसा उत्तरमीमांसा इति दर्शनयोः विषयः। एवं न्याय सांख्यतत्त्वं 25 तत्त्वानां सृष्टेः आरभ्य यथा प्रकृतितत्त्वं भवति, प्रकृतित्वं पुरुषतत्त्वस्य सान्निध्ये एव पुनः शक्तिं प्राप्नोति, सामर्थ्यं प्राप्नोति, सर्जन सामर्थ्यं, प्रकृतेः महत्तत्त्वम् उत्पद्यते, महत्तत्त्वात् अहङ्कारतत्त्वं, अहङ्कारतत्त्वे पुनः सात्विकः अहङ्कारः, राजसिकः अहङ्कारः, तामसिकः अहङ्कारः इति भवति। पुनः तामसिक राजसिक अहङ्कारयोः द्वारा यथा पञ्च तन्मात्राः जायन्ते, एवं रूपेण पंचभूतानि, अनन्तरं पंचकर्मेन्द्रियाणि, पंचज्ञानेन्द्रियाणि, मनः इत्येवं 25 तत्त्वानि इति सृष्टितत्त्वं परिगणयति सांख्यतत्त्वं। ततः यत्र मनः इति भवति, मनः एव प्रधानतया स्वीकृत्य योगतत्त्वं चिन्तयति। सर्वस्यापि दर्शनस्य परमसिद्धान्तः कुत्र तिष्ठति इति चेत् आत्मदर्शने पर्यवस्यति। तादृशम् आत्मतत्त्वस्य दर्शनम् एव, अत एव धर्म अर्थ काम मोक्ष इति चत्वारः अस्माकं पुरुषार्थाः तिष्ठन्ति। पुरुषैः अर्ध्यन्ते इति पुरुषार्थाः। पुरुषः नाम पुरी, शरीरे शेते इति पुरुषः। एवं देहिनः ये वयं भवामः, मनुष्य शरीरं प्राप्तवन्तः वयं भवामः, तेषां सर्वेषामपि अवश्यम् आप्यतया चत्वारः पुरुषार्थाः जगति उपदिष्टाः वर्तन्ते, धर्म अर्थ काम मोक्ष। तत्र मोक्षः एव सर्वेषाम् अत्यन्तं पारमिकः, तत्र किं एतदस्ति नाम अपेक्षा भवति इति चेत् तादृशं मोक्षं प्राप्तुम् उपायः कः भवति इति चेत् धर्मः भवति। अतः आयुर्वेदस्यापि लक्ष्यं तदेव, धर्मार्थ काम मोक्षाणाम् आरोग्यं मूलमुत्तमम्, रोगाः तस्य अपहर्तारः श्रेयसो जीवितस्य च इति प्रथमः श्लोकः भवति चरकसंहितायाः। अतएव आयुर्वेदस्य किं तत्र कार्यं मनुष्यजीवने इति वयं चिन्तयामः चेत्, मनुष्याणां
धर्म अर्थ काम मोक्ष इति चतुर्णां पुरुषार्थानां सम्पादनाय शरीरमाद्यं खलु धर्म साधनम् इति धर्मस्य अनुष्ठानार्थं परमं साधनम् आरोग्यं शरीरं रोगरहितं शरीरम् अतः शरीरे रोगराहित्यस्य सम्पादनाय अयं वेदः ऋग्वेदस्य उपवेदत्वेन वा अथवा अथर्ववेदस्य उपवेदत्वेन वा भूमौ ऋषिभिः अवतारितः तथा भूतेषु अनुक्रोशं पुरस्कृत्य तपोपवासाध्ययन ब्रह्मचर्यं व्रतायुषाम् इति चरकः वदति। भूलोके एते जनाः मानवाः तपः कुर्वन्ति, उपवासम् अनुतिष्ठन्ति, वेदाध्ययनं कुर्वन्ति, शास्त्राध्ययनं कुर्वन्ति, बहूनि व्रतानि आचरन्ति। एतत् सर्वं धर्मकार्यं कर्तुम् आरोग्यम् अपेक्षितम्। अतः वयम् आरोग्यशास्त्रं मनुष्याणां अथ अन्यथा इदम् आरोग्य तत्त्वम् आयुर्वेद तत्त्वं सर्वं ब्रह्मा स्मृत्वा आयुषो वेदं प्रजापतिमजिगृहत् इति वदति। नारायणस्य उपदेशात् ब्रह्मा सर्वं ज्ञानं सम्पाद्य ततः परं सः प्रजापते दक्ष प्रजापतेः सक्तवान्। पुनः ददौ सः दक्षाय पुनः दक्ष अश्विनी कुमाराभ्याम् अश्विनी कुमारो देवेन्द्राय देवेन्द्रः भरद्वाजाय भरद्वाजः निमये इति ऋषि परंपरा। एवं ऋषि परंपरायां मात्रं यदासीत् इदम् आयुर्वेद तत्त्वं तत् लोके जनाः सामान्याः अपि इदानीं कलियुगे बहु श्रमम् अनुभवन्ति। ते अपि अवश्यं मोक्षं प्राप्नुयुः इति बुद्ध्या अत्यन्त मनुष्येषु दयया महर्षयः आयुर्वेदं भूलोके अवतारितवन्तः। परन्तु इदं तु शास्त्रं वेदादारभ्य आयुर्वेद पर्यन्तं वेदः तु सर्वं वदति। वेदांत तत्त्वं तु परब्रह्म विषये वदति। तच्च परब्रह्म अनिर्वचनीयं दर्शनेन वयं द्रष्टुमेव न शक्नुमः तादृशं किञ्चित् तत्त्वं केवलं ऋषीणां ज्ञानेन एव तत् ज्ञानैकमात्रं लभ्यं तत् ज्ञानं नाम ब्रह्मतत्त्वं। परन्तु ततः आरभ्य एकं शास्त्रं वैद्यमध्यात्मकं वा सौख्यं चैकं सुखं वा तपो वा वन्द्यश्चैको भूपतिर्वा यतिर्वा ह्येकं कर्म श्रेयसं वा यशो वा। अतः एकं शास्त्रं वैद्यमध्यात्मकम् अध्यात्मशास्त्रम् इति वेदान्तशास्त्रं यत् वदति मोक्ष उपायं तमेव मोक्ष उपायम् आयुर्वेदोऽपि वदति। अतः वेदस्य वेदान्तस्य आयुर्वेदस्य साक्षात् सम्बन्धः अस्ति। परन्तु एतत् सर्वं वेदतत्त्वम् इति कारणेन वेदस्य यद्यपि भाषा नास्ति तत्र केवलं शब्दराशिः परन्तु वेदस्य अर्थं ज्ञातुम् अर्थं प्रसारयितुं वेदोक्तकर्मणाम् अनुष्ठानार्थं महर्षयः बहु परिश्रमेण संस्कृतभाषां ते निर्मितवन्तः। सम्यक् कृतं संस्कृतम्। सो एते ऋषयः वेदार्थं शास्त्रार्थं सर्वे जनाः यथावत् समानतया अवगच्छन्तु इति तत्र एक मीडियम रूपेण संस्कृतभाषां ते सम्पादितवन्तः उत्पादितवन्तः। अतः वैदिकम् इदानीं लायर् इति भवति चेत् लीगल विषयेषु आङ्ग्लभाषा एव प्रयुज्यते। तत्र बहुधा लाटिन् पर्यायशब्दाः संज्ञारूपेण अस्माभिः परिभाष्यन्ते। सुमोटो इति वदन्ति, स्टेटस् को इति वदन्ति। एते सर्वेपि आङ्ग्लशब्दाः न, एते लाटिन् शब्दाः भवन्ति, ग्रीक् शब्दाः भवन्ति। एवं प्राचीन व्यवहारेषु ये शब्दाः आसन् तानेव शब्दान् आधृत्य अद्यापि वयं जनाः व्यवहारं कुर्मः। एवमेव प्राचीन शब्दः अयं वेदशब्दः, वेदशब्दात् निर्मितः शब्दः संस्कृतशब्दः। अतः आसेतु हिमाचलं वर्तमानानां सर्वेषामपि भारतीयानां समानतया आयुर्वेदस्य विषये ज्ञानं भवेत् इति चेत् तत्र समान कामन् लैंग्वेज इति किञ्चित् आवश्यकं भवति। तच्च संस्कृतभाषा एव भवितुमर्हति। यतः अन्यः तु प्रादेशिकभाषाः तत् कार्यं कर्तुम् असमर्थाः भवन्ति। इदानीं कश्चन असम राज्ये भवति, मणिपुर राज्ये भवति, मेघालय राज्ये भवति, वयम् अत्र तमिळ्नाडु राज्ये स्मः। तत्रत्यः कश्चन अत्र आगच्छति, सः रुग्णः भवति चेत् तेन वयं कथं व्यवहरामः? अथवा इतः कश्चन तत्र गच्छति, अस्वस्थः भवति, तत्रत्य वैद्यः कथम् एतेन सह व्यवहरति? अत एव सर्वत्रापि जनाः एवं राजकीय व्यवहारे अपि ब्रिटिश जनानां प्रवेशात् पूर्वं, महम्मद जनानां प्रवेशात् पूर्वं भारतं किं नासीत् वा? आसीदेव। तर्हि एकैकः दाक्षिणात्यः कश्चन राजा
उत्तरदेशं गत्वा तत्रत्य राज्ञा सह कथं वा व्यवहृतवान् भविष्यति? अवश्यं संस्कृतेनैव। इतः अस्माकं राजेन्द्रचोळन् राजराजचोळन् तमिळ्नाडुराजानः सौत् ईस्ट् एशिया इति कथ्यमानेषु काम्बोज, इन्दोनेशिया, जावा, सुमत्रा, थाईलैंड एवं बहुषु सौत् ईस्ट् एशिया मध्ये प्रभावः तदातनकाले तत्रापि आसीत्। अतः लोके सर्वत्रापि प्रचारे संस्कृतभाषा एव निश्चयेन आसीत् इति वयं वक्तुं शक्नुमः। भारतेपि यद्यपि अनेके राजानः चेर, चोळ, पाण्ड्य, कळभ्र इति वदन्ति, ते सर्वे आसन्, परन्तु भिन्न भिन्न भाषाभाषिणः कथम् एकं विषयम् आधृत्य अन्तः राज्य स्तरेषु विद्यमानानां विषयाणां विषये ते चर्चां कया भाषया कृतवन्तः भविष्यन् इति वयं चिन्तयामः चेत् इंग्लिश भाषायाः प्रवेशात् पूर्वम् अन्यासां भाषाणां प्रवेशात् पूर्वं संस्कृत भाषा एव प्राचीनकालतः अद्यपर्यन्तम् आसीत् इति कारणेन सर्वत्रापि व्यवहारभाषा संस्कृतभाषा एव आसीत्। तया एव भाषया गत 50-60 वर्षपूर्वमपि आयुर्वेदः, नमेवम् आयुर्वेदः, सर्वाण्यपि शास्त्राणि संस्कृतमाध्यमेन एव उपदिष्टानि भवन्ति। विचार विनिमयः संस्कृत भाषया भवति। यथा संस्कृतमेव शास्त्रं, सर्वमपि शास्त्रं संस्कृत भाषया एव रचितमस्ति। अतः यया भाषया यत् शास्त्रं रचितं तया एव भाषया तस्य पठन पाठनम् अध्ययन अध्यापनं सर्वं भवेत्। तद्विरुद्ध्य इदानीं वयं यत्किमपि कार्यं कुर्मः तर्हि अस्माकं मध्ये पान् इंडियन् औट्लुक् इति यद् भवति तत् इदानीं नष्टं भवति। विश्वस्मिन् यत्र कुत्र वा जनाः भवन्तु ते सर्वेपि यदि संस्कृतं जानीयुः, संस्कृतमाध्यमेन आयुर्वेदस्य अध्ययनम् अध्यापनं च कुर्वन्ति, तर्हि सर्वत्रापि ऐकमत्यं भवति। अत्रत्यम् औषधं तत्र फलति, तत्रत्यम् औषधम् अत्रापि कार्यं करोति। यतः सर्वाः अपि औषधयः सर्वत्र न सम्पद्यन्ते, तत्र विद्यमानम् अपेक्षितं वातावरणं सर्वत्र नास्ति। अरुणाचलप्रदेशे यत् तत्र ड्रग्स् अथवा हेर्ब्स् उत्पद्यन्ते तत्सर्वं वयम् अत्र तमिळ्नाडु शीतोष्णे वयम् उत्पादयितुं न शक्नुमः। तर्हि इतः कतिचन तत्र गच्छेयुः, ततः कतिचन अत्र आगच्छेयुः इति परस्परम् आशय विनिमयार्थं, द्रव्य विनिमयार्थं, व्यवहार विनिमयार्थं च संस्कृतभाषा एव अस्माकम् अत्यन्तं तत्र प्रशस्ततमा आसीत् पूर्वम्। इदानीमपि सा एव भाषा अध्ययन अध्यापने इति भवेत् सर्वत्रापि भारते, तर्हि आयुर्वेदस्यापि उन्नतिः अवश्यं भविष्यति इति एतावता मम वचनानि समापयामि। अवश्य मम अवकाशदानाय भविष्यद्भारत निर्वहित्रेभ्यः अहं मम हार्दं धन्यवादं प्रकटयामि। नमो नमः। नमस्काराः आचार्याः, भवतां भाषणेन वयं सन्तुष्टाः भवामः। सत्यं यत् आयुर्वेदक्षेत्रे यः विषयः पाठ्यते तत् प्रायोगिके न दृश्यते, तत् सर्वं तत् भाषान्तरेण तत् चलति इति किञ्चित् विषादास्पदः विषयः भवति। परं तत्र किञ्चित् शनैः तत्र पुनः संस्कृतभाषायाः प्रायोगिकरूपेण आगच्छति चेत् सम्यक् भवति इति आचार्याणां वचांसि द्योतयति। इदानीं वैरमुत्तुमहाभागाः भवताम् अधीने। हरि ओं सर्वेषां मम विनीतनमस्काराः। ॐ सदा बालरूपापि विघ्नाद्रिहन्त्री महादन्ति वक्त्रापि पञ्चास्य मान्या विदीन्द्रादिमृग्या गणेशाभिधामे विधातं श्रेयं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्दं न जानामि पद्यं न जानामि गद्यं चिदेका षडाश्या हृदि द्योतते मे मुका निस्सरन्ते गिरिश्चापि चित्रम्। अस्मिन् शुभदिने संस्कृते आयुर्वेदस्य विषये मम
स्वल्पवचनानि वक्तुम् अत्र अवकाशं दत्तवन्तः। भविष्यत् भारतस्य गणस्य मम हार्दिकं धन्यवादं निवेदयामि। इदानीम् अस्माकम् आचार्यवर्याः प्रोफेसर् डॉक्टर वेणुगोपाल् महोदयाः इदानीन्तनकाले संस्कृतेन आयुर्वेदस्य आवश्यकता किं, वेदकालारम्भे इदानीन्तनकालपर्यन्तं कीदृशानि परिवर्तनानि जातम् इत्यस्मिन् विषये अस्मान् बोधितवान् महोदयः। महोदयः उक्तवान् संस्कृतम् इति। तदेव अहं तु आयुर्वेदछात्रः अस्मि। आजीवनपर्यन्तं सर्वे अपि छात्राः एव भवामः। संस्कृतम् इत्युक्ते समिति उपसर्गस्य कृ धातोः प्रत्ययस्य योजनेन सम्यक् यत् कृतमस्ति तत् संस्कृतम् इति। तद् आयुर्वेददृष्ट्या वयं पश्यामः चेत् उपसर्गः वादम् इति वयं चिन्तयितुं शक्नुमः। अप्रवृत्तान् वेगान् प्रवर्तयति वायुः इति कारणेन उपसर्गः अपि समानमेव कार्यं करोति इति कारणेन उपसर्गः वातम् इति वयं स्वीकर्तुं शक्नुमः। धातुः एकपदस्य मूलरूपं ददाति। स्थिरगुणसहितं यदस्ति अस्माकम् आयुर्वेदे तद् कफम् अस्ति। एवमेव पित्तं तु प्रत्ययाः अस्ति। पदस्य रूपस्य परिवर्तनं कर्तुं यत् शक्यते तद् पित्तमिति। त्रयः एव दोषः अस्माकम् आयुर्वेदशास्त्रे उक्तमस्ति। तदेव अस्माकं तिरुकुरल् मध्ये अपि वदन्ति, मिगिनुं कुरैनुं नोय् सेय्युं नूलोर् वळिमुदला एण्णिय मूன்று इति। वयं सर्वे तत् अपि जानीमः, पठितवन्तः, श्रुतवन्तः च। सरलसंस्कृतेन आयुर्वेदस्य अध्ययनं कर्तुं शक्यते इति एक उत्तमः विचारः सर्वेषाम् आयुर्वेदछात्राणाम् आयुर्वेदबान्धवानां मनसि भवितव्यम्। यत् तादृशम् अस्ति चेदेव यत् नूतनाः जनाः, नूतनाः छात्राः आगच्छन्ति आयुर्वेदस्य पठनार्थं, तदा ते एव फ्यूचर् आयुर्वेद ऐकान्स् इति वयं चिन्तयितुं शक्नुमः। तदा निश्चयेन अस्माकं कृते दत्त एक ड्यूटी इति अस्ति, दायित्वम् अस्ति, सरलसंस्कृतेन शास्त्राध्ययनं कर्तुं शक्नुमः इत्यस्य निरूपणं कर्तुं। तदर्थं मम चिन्तनानि किञ्चित् अस्ति, तद् अत्र अहम् उपस्थापनं करोमि। सर्वप्रथमम् अस्माकम् आयुर्वेद पठनार्थं ये छात्राः आगच्छन्ति तेषां कृते वयं किं पाठयामः, 10 दिन सम्भाषणशिबिरं पाठयामः। तदनन्तरम् आयुर्वेदं कृते एवमेव इति पदार्थविज्ञानम्, अष्टाङ्गहृदयम् इत्यादि सब्जेक्ट्स् वयं पाठयामः। ततः पूर्वम् अहं तु चिन्तयामि यत् एकाक्षरशब्दकोशम् इति वयं यत् जानीमः तस्य एक दर्शनं निश्चयेन सर्वेषाम् आयुर्वेद प्रारम्भछात्राणां कृते दातव्यम् इति। किमर्थम्? आयुर्वेदम् इत्युक्ते सर्वमपि त्रिदोषमेव इति ये इदानीम् आयुर्वेदं पठन्ति, ये पूर्वं पठितवन्तः, इतः परं ये पठिष्यन्ति, ते सर्वे जानन्ति। अथवा यावत् कालं गच्छति तावत् कालं ते एतद् त्रयोदोषाणां कृते एव सहजीवनं करणीयम् इति। एकाक्षरशब्दकोशे आद्यग्रन्थं तु अस्ति अस्माकं चरकसंहिता इति। अस्माकम् आचार्यवर्याः अपि तत् सूचितवन्तः। सदा सर्वदा आयुर्वेदं स्मरामः चेत् सर्वम् अवगम्यते अस्मिन् प्रपञ्चे। प्रपञ्चम् इत्युक्ते प्रकर्षेण पञ्चीकरणं कृतम् इति प्रपञ्चम् इति वयं जानीमः।
चरकः आद्यग्रन्थः। च र क इति अक्षरत्रयाणां मेलकमस्ति तत्र। च इत्युक्ते चन्द्रः इति, चन्द्रः सोमः, तदेव कफः इति, सोमात्मकं कफम्। रविः इति, रवि तु सूर्यः, सूर्यम् अस्माकं दोषमध्ये पित्तम् इति स्थानम् अलङ्करोति। क इत्युक्ते कर्ता, कर्ता वायुः अस्ति, तदेव वादम्। वायुपित्तकफश्चेति त्रयोदोषसमासतः। एवं प्रारम्भतया वयं वायुपित्तं कफश्चेति त्रयोदोषसमासतः एवं वयं वदामः चेत् किम् एतद् वायुपित्तकफः इत्युक्ते ते एक भिन्नदृष्ट्या ते पश्यन्ति प्रायशः। तस्य परिवर्तनार्थम् एकाक्षरशब्दकोशम् अस्माकं कृते बहूनि स्वल्प उदाहरणानि एवमेव बहु उपयोगकराय भवेत् इति अहं चिन्तयामि। चन्द्रः, रविः, कर्ता, एतद् वयम् आङ्ग्लभाषया अनुवादं कृत्वा तदनन्तरं कर्ता इत्युक्ते डूयर् कर्ता इति संस्कृते वयं वदामः। तदेव अस्माकं शरीरे वाददोषं करोति। तदेव वादं पित्तं कफम् इति अस्माकं शरीरे त्रयः एव दोषः अस्ति। तद् दोषं सब्स्ट्राटं कृत्वा एव अस्माकं कृते स्वास्थ्यावस्था तदेव आतुरम् इति वयं परिवर्तनं कुर्मः, तद् भवेत् इति वयं निश्चयेन सरलतया बोधयितुं शक्नुमः। तदेव सरलसंस्कृतेन शास्त्राध्ययनम् इति यत् आयोजिताः चिन्तितवन्तः इति अपि मन्ये। चरकसंहिता आद्यग्रन्थः अस्ति, तदुपरि एव सर्वेषाम् आयुर्वेदं वा तद् आयुर्वेदम् इति पदं सः वदति वा अथवा तद् पूर्वं श्रुतवान् वा इति अहं न जानामि इति एकः अस्ति इति वयं चिन्तयामः। सः निश्चयेन चरकसंहिता अथवा शुश्रुतसंहिता इति अस्य पदं सः जानाति एव। चरकसंहिता विभिन्न स्थलेषु विभिन्न स्तरे विभिन्न अर्थम् अस्माकं कृते बोधयितुं शक्यते। वयम् इदानीम् ए फार् आपिल् इति वयं यद् पठामः, तद् 10 वर्ष अनन्तरं वयं गत्वा तद् समानपुस्तकं स्वीकृत्य पठामः चेदपि ए फार् आपिल् एव भवेत्। किन्तु चरकसंहिता तादृशं न भवेत्। धर्मार्थकाममोक्षाणाम् आरोग्यं मूलमुत्तमम्, एवं वा? धर्मम् इत्युक्ते किं? धर्मार्थं वयं किं करणीयं? शरीरमाद्यं खलु धर्मसाधनं भवति। अपो शरीरं रक्षणाय वयं किं करणीयं? तद् कुत्र स्पष्टं सूचितमस्ति? अस्माकं कृते हितं यद् अहितं यद् एतत् सम्पूर्णं कुत्र उक्तमस्ति तद् वयम् अध्ययनं करणीयं। इत्युक्ते कुत्र गन्तव्यं, कुत्र द्रष्टव्यम् इत्यादि प्रश्नस्य उत्तरम् आयुर्वेदे अस्ति, सम्पूर्णतया चरकसंहिता मध्ये अस्ति इति मम अभिप्रायः। तत्रैव उक्तमस्ति, अत्र यत् न उक्तं तद् कुत्रापि न द्रष्टुं शक्यते। अत्र यत् सर्वम् अस्ति तत् सर्वमपि अत्रैव अस्ति। भवान् कुत्रचित् गत्वा तस्य अन्वेषणं कर्तुं प्रयत्नमपि कर्तुं तादृशं कठिनं न भवतु। अत्रैव अहं सम्पूर्णं सरलम् इति रीत्या पुटीकृत्य अत्रैव लिखितवान् अस्मि इति चरकाचार्यः अस्माकं कृते एक उत्साहः, मनोबल, मनोधैर्यम् अस्माकं कृते ददाति। एवं इत्युक्ते अध्यापकानां तोषणीयम्, आतुराणां तु पोषणीयं, तदा अध्येतॄणां तदेव विद्यार्थिनां बोधनीयम् इति त्रिवेणी संगमत्वेन अस्माकम् आयुर्वेदं वर्तते इत्यस्य सन्तोषस्य विषयः अस्ति। निश्चयेन वयम् अपि चतुष्टयम् आयुर्वेदछात्राः, आयुर्वेदवैद्याः चतुष्टयम् इत्यस्य पदं
सदा सर्वदा प्रथमवर्षारभ्य अन्तिमवर्षपर्यन्तं ते पठितवन्तः स्युः। किमर्थम् इत्युक्ते भिषक् द्रव्याणि उपस्थात रोगिपादचतुष्टयं द 4 पिल्लर्स् आफ् ट्रीट्मेण्ट् इति वयं पठितवन्तः। समानमेव अस्माकं सरलसंस्कृतेन शास्त्राध्ययनार्थं चतुष्टयम् अस्ति। तद् तु स्वाध्यायः, स्व अनुभवः, स्व अभ्यासः, स्व अनुसन्धानम्, स्व अध्ययनं करणीयम्। स्व अध्ययनं कथं करणीयम्? अस्माकं लोके विद्यमानं यत् उत्तमम् उचितं शास्त्रमस्ति आयुर्वेदं, तस्य दर्शनमेव पुण्यं, तस्य पठनम् इतोपि पुण्यं। तादृश एका स्थितिः अस्माकं कृते लब्धमस्ति। तस्य उत्तमः प्रयोगः कथं कर्तुं शक्नुमः इति प्रतिदिनं ये विचिन्तयन्ति ते निश्चयेन स्वाध्यायं कुर्वन्ति एव, तत्र कोऽपि संशयः नास्ति। इति कारणात् एव शुश्रुताचार्यः अपि बुद्धिमेधकरो गणः इति एकः वदति। इदानीं गणः इत्युक्ते सर्वे आयुर्वेदवैद्याः छात्राः चिन्तयन्ति प्रायशः, ओ गणः इत्युक्ते कानिचित् द्रव्याणि भवेत्, तद् द्रव्याणि उपयुज्य वयं कषायं, चूर्णं, लेह्यम् इत्यादि वयं कुर्मः इति चिन्तयन्ति। तादृशम् अस्मिन् गणे तद् भिन्नं भवति। किं? सतत अध्ययनं, वादः, परतन्त्र अवलोकनं, तद्विद्य आचार्य सेवा, एते मेधायुकरा गणा भवति। अतः प्रथमस्थानः एव दत्तमस्ति स्वाध्यायनिमित्तं, तदेव सतत अध्ययनम् इति सुश्रुताचार्यः अपि वदति। सुश्रुताचार्यः यद् वचनम् उक्तवान् तदेव अनुसृत्य स्वाध्यायं वयं करणीयं। स्वाध्यायः अस्माकम् आचार्यवर्याणां सह तेषां मार्गदर्शनेन वयं कुर्मः चेत् अस्माकं कृते एकः अनुभवः भवेत्। तस्य यथार्थदृष्ट्या तद् अङ्गीकरणीयं, स्वीकरणीयं, तद् मनसि सदा सर्वदा निधाय चिन्तनीयं, बहुधा विचारणीयं च। तदा एव अस्माकं कृते एक शैली भवति, तद् वयं सदा सर्वदा अभ्यासं करणीयं। तद् अयम् अभ्यासं कुर्मः चेत् तदनन्तरम् एव अन्तिममस्ति अनुसन्धानम् इति। रिसर्च्, बहुविधं रिसर्च् करणीयम्, अनुसन्धानं करणीयं, गवेषणं करणीयं। तद् कथम् एतस्य अन्तिम रिसल्ट् आगतं, ततः पूर्वं तद् कुत्र आसीत्, इदानीं पर्यन्तं what are the modes of transformation इत्यादि विषये वयं विचारयामः चेत् सदा सर्वदा अस्माकं मनसि भवेत् अस्माकम् आयुर्वेदम् इव इति विश्वासः। अस्माकं चरकसंहिताविषये एव बहुविधं वक्तुं शक्नुमः। च इत्युक्ते चारित्र्यम् इति वक्तुं शक्नुमः। चारित्र्यं रमन्ते, रमन्ति, रमन्ते मनोहारित्वं च दुर्लभं वचः। का इत्युक्ते मनः, ज्ञानम् इति, अथवा ज्ञानं, यथार्थज्ञानम् अथवा ब्रह्मम् इति वयं वदामः, परब्रह्मम्। अकयप्रभविशम्भूयामः ज्ञानम् सर्वं सङ्गीकृत्य एकस्मिन् कोणे स्थापयामः चेत् चरकः इत्युक्ते ज्ञानानन्दचारित्र्यं। महर्षि इति एक व्यक्तित्वेन तद् भिन्नं भवति। शब्दानुगुणं वयं पठामः चेत् ज्ञानानन्दचारित्र्यमस्ति आचार्यः चरकः। अतः तस्य एवं सामान्यं यत् क्रियते पठनं, ततोपि भिन्नं वयं स्वीकुर्मः चेत् इतोपि सुलभतया सरलतया शास्त्राध्ययनं वयं कर्तुं शक्नुमः इति एक चिन्तनमस्ति। वयं सर्वेषां पठितवन्तः,
आयुर्वेदछात्राः पञ्चतन्त्रकथा इति तत्र प्रथमा कथा नापिता वयं सर्वे जानीमः। एवं तस्य मारल् उक्त्वा अहम् इदानीं समापयामि। अस्य वर्गस्य अथवा अस्य चर्चायाः कन्क्लूषन् अपि एवं भवेत्, एवं भवति चेत् उत्तमा भवेत् इति मम चिन्तनं। सुदृढं सुपरिज्ञातं सुश्रुतं सुपरीक्षितं तन्नरेण च कर्तव्यम् अस्माभिः अत्र च यत्कृतम्। सर्वेषाम् आयुर्वेद बान्धवानां च कर्तव्यम् अस्माभिः अत्र च यत्कृतम्। अत्र अस्माभिः यत् कृतवन्तः तादृशं निश्चयेन सर्वेषाम् आयुर्वेद छात्राः बहु उत्साहेन सर्वसंस्कृतया शासनं तेषां मनसि तेषां जीवने तस्य बेसिक् प्रिन्सिपल् वयं यत् वदामः तद् निश्चयेन भवेत्। रोगनाशाय तदेव सिद्धि इति अष्टाङ्गहृदये चिकित्सास्थाने सिद्धि आमय निवृत्तिः इति सर्वेषाम् आयुर्वेद छात्राणां वैद्यानां च एक एम् आमय निवृत्तिः। एषः आयुर्वेद वैद्यः अस्ति, तस्य कृते वयं गच्छामः चेत् निश्चयेन अस्माकं कृते यत् रोगपीडनमस्ति तद् गच्छेत् इति एक विश्वासः आतुराणां मनसि भवितव्यम्। तदर्थं शास्त्राध्ययनम् आवश्यकम्। वयं तु स्वीकृत्य गच्छन्तः कराः इव न भवामः, कदापि पाठशालायां वयं न भवामः एव इति एक संकल्पः आत्मविश्वासः अत्र वयं स्वीकुर्मः। चन्दनभारवाही भारस्य वेता न तु चन्दनस्य, एवं हि शास्त्राणि बहून्यधीत्य चार्तेषु मूढाः करवत् वहन्ति। वयं करवत् न वहामः, वयं तु चन्दनस्य मूल्यं जानीमः, तद् कथं नेतव्यम् इति विचिन्त्य वयं नयामः, साधयामः च। आयुर्वेदे संस्कृतभाषा तदेव अनुवर्तयामः, इदानीन्तनशैलीं परिवर्तयामः, साधयामः संस्कृतेन। सर्वमपि शास्त्रोक्तम्। सर्वेषां महार्तिकधन्यवादः। महान् धन्यवादः वैरमुत्तु महोदय। इंटर्नशिप इति शब्दस्य आयुर्वेदे विशिखानुप्रवेशः इति नाम। अध्ययनं समाप्य सत्यं सत्यं विशिखानुप्रवेशः इति सुश्रुताचार्यः वदति। अतः विशिखानुप्रवेष्टा यः इंटर्नशिप करोति सः विशिखानुप्रवेष्टा। स्त्री चेत् विशिखानुप्रवेष्ट्री अथवा सत्यं प्रवेष्ट्री इत्येव भवति। अतः भवतः वर्षम् एकं यावत् इतोपि भवतः किं कर्मकौशलं भवान् सम्पादयिष्यति। सम्पाद्य आयुर्वेदस्य प्रचारं प्रसारं च भवान् अत्यन्तं सम्यक् भवान् करिष्यति इत्यत्र अस्माकं पूर्णः विश्वासः अस्ति। भवतः नेतृत्वे इदानीम् एकः नूतनगणः अपि निर्मितः भवति, आयुर्धात्री इति नाम्ना। तत्र छात्रेभ्यः आन्लैन् द्वारा ये छात्राः पठन्ति तेषाम् आयुर्वेदविषये यदि तत्र कक्षासु अध्यापकाः पाठयन्ति ततोपि अपर्याप्तम् इति चिन्तयतां छात्राणाम् अग्रे किञ्चित् साहाय्यार्थम् एक ट्यूशन् रूपेण ट्यूटोरियल् रूपेण आयुर्धात्री इति कार्यक्रमः अस्माभिः आरब्धः अस्ति। वालण्टियर्स् अपि 100 जनाः इदानीम् आगताः।
छात्राः अपि शताधिकं जनाः प्राप्ताः। तस्मिन् कार्ये वयं सर्वेपि मिलित्वा यथा एकः अपि छात्रः आयुर्वेदशास्त्र अध्ययने प्रविष्टः निराशः न भवेत्। अहं तु सम्यक् पाल्ये, मम तु कार्यं, मम साहाय्यम् अयम् आयुर्वेदसमाजः करोति, अध्यापकसमाजः करोति, मम सीनियर् जनाः कुर्वन्ति, अन्ये सर्वेपि मम योगक्षेमं चिन्तयन्ति इति विश्वासेन एकैकः अपि आयुर्वेदं पठति चेत् अवश्यं फ्राटर्निटी इति यद् वदामः, सौभ्रात्रं, तत्र सर्वेषामपि दार्ढ्यं ते सम्पादयन्ति, येन आयुर्वेदस्य प्रगतिः अवश्यं सम्यक् भवति। तत्र संस्कृतस्यापि भागः अत्यन्तं सुदृढः भवितुमर्हति इत्यत्र अस्माकं निश्चयेन विश्वासः अस्ति। अतः एतावत्पर्यन्तं कार्यक्रमं सश्रद्धं श्रुतवद्भ्यः सर्वेभ्यः अपि श्रोतृभ्यः अहं मम हार्दं धन्यवादं समर्पयामि। त्यागुजी। एवं श्रोतृषु यः कोऽपि स्व अभिमतं प्रदर्शयितुमिच्छति चेत् भाषणाय रिक्वेस्ट् ददतु। एकस्य अत्र भाषणे अवकाशः दातुं शक्नुमः। तदनन्तरं वयम् अमुं कार्यक्रमं समापयामः। If anybody is interested in conveying any idea or opinion, whatever it is, at least one will be given a chance to share his views here. If not in Sanskritam, of course, in English or Tamil even, or even Hindi. "24 people are now watching this program, listening this program. Anyone, if has any idea to convey here, is no free." न कस्यापि प्राप्तं तर्हि विनोदः। विनोद अस्ति वा? भवतां भाषणं न श्रूयते। एकस्य रिक्वेस्ट् प्राप्तं, किच्च महाभागः ते भाषन्ते। सर, यू कैन स्पीक सर। नमस्कारः महोपाध्याय वेणुगोपाल महोदय, प्रणामः. I'm still a student of Sanskrit, but the great thing what I understand, my friend has referred me to this forum today, and I had a great chance to hear Mahopadhyaya Venugopala Mahodaya and Dr. Vairamuthu Mahodaya. The great thing I want to resonate here is, though a person has like a ruchi for Sanskrit or a smarana of Sanskrit, whether he has it or not, being a Bharatiya, whenever we listen to Sanskrit, we have that innate feeling of natural understanding of the Sanskrit knowledge. Though the topic of matter here is with Ayurveda and learning of Ayurveda and how it is essential to learn Sanskrit and resonate upon learning Ayurveda, that's what the topic of interest for today's thought is. But the great takeaway what we got here is learning Sanskritam itself will help us to understand more and more Upavedams like Ayurvedam and other great treasures what this Bharatam holds. That's a great takeaway what we took from this session. And we all in a complete resonance that even hearing Sanskrit, though we don't have a great great knowledge in it to understand it, but we can almost understand what each and every sentence our Mahopadhyaya
don't know Sanskrit in a very fluent way, but we can still understand and we are still alive in the conversation what Mahopadhyaya Venugopal Mahodaya and Dr. Vairamuthuji told us. So that is the great blessing what each and every Bharatiya has in this country. And I would request Mahopadhyaya Venugopalaji to have more and more lively space conversations whenever possible with his free time. Thank you, sir. Dhanyavadaha, Mahodaya. नाम ईदृशः किञ्चन उत्तमः कार्यक्रमः अस्माभिः अद्य आरब्धः इति सर्वेभ्यः श्रोतृगणेभ्यः एवं अस्मान् अनुगृहीतवद्भ्यः अस्माकम् आचार्येभ्यः पुनः वैरमुत्तु महोदयेभ्यश्च महान् धन्यवादाः कृतज्ञताश्च समर्प्यते। अयञ्च कार्यक्रमः इतः प्रति अनुराधा नक्षत्र दिने भविष्यति इति अस्माभिः निश्चितमस्ति। अतः तच्च दिनं पुनः आगामि मासस्य 20 दिनाङ्के दट् इस् 27/2021 दिने आगमिष्यति इत्यतः तदानीं नूतनेन विषयेन साकं वयं सर्वे पुनः मिलामः इति सर्वेभ्यः धन्यवादान् श्रोतृगणेभ्यः नमस्कारान् च समर्प्य वयम् अत्र विरमामः। महान् धन्यवादाः सर्वेभ्यः।